श्री गणेशाय नमः। अथ श्री त्रैलोक्यमंगलात्मकं नाम लक्ष्मी स्तोत्रम्। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते। नमो मायागृहीतांगी नमोस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तुते। महामाये विष्णुधर्मा पत्नी रूपेण हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते। विचित्रवसने देवी भयदुःखविनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते। साधकाभीष्टते देवी अन्नदानरते नघे विष्णवानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते। षड्कोणपद्ममध्यस्थे षडंग युवती मयि ब्रह्मण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते। देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते। पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरां तस्य च न समृद्धिः स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यां कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितां ब्रह्मविद्यास्वरूपश्च महेश्वर्यप्रदायकां। पठनाद्धरणमर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनाद्देवाः सर्वेश्वरमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः। युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात्। प्रीतिमन्योन्यतः पीत्वा कमला निश्चलागृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशताञ्चास्य पुरस्चारविधिः स्मृतः। भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यदि कंठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः। अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः। इन्द्राद्याः सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत्। संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः। सर्वैश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा। ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः। एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य शोचिरान् मृत्युमवाप्नुयात्।
यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहेतु तस्य विघ्नं न कुत्रचित्। भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां। यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः। गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां। सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे। यत्र तत्र न वक्तव्यं मया तु परिभाषितां। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम्। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भोर्जपत्रे महेश्वरी। लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च। पठित्वा भोजयेद्विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेदविश्वासी रात्रौ भक्तिपरायणः। तस्य सर्वार्थसिद्धिस्यात् सत्यं सत्यं महेश्वरी। षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षड्मासार्वेत्रिभिमासे खेचरौ भवति ध्रुवम्। अपुत्रो लभते पुत्र अधनो धनवान् भवेत्। आरोग्ये बलवास्तस्य राजा च दासतां यात्। य एवं कुरुते धीमान् स एव कमलापतिः। स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया। बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः। धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां। लक्ष्मी स्तोत्रं महापुण्यं संसारणावतारकं। ऋजवे सुचरित्राय विष्णुभक्तिपराय च। दातव्यं च प्रयत्नेन परमं गोपनन्तिदाम्। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तु ते। नमो मायागृहीतांगी नमोस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तु ते। महामाये विष्णुधर्म पत्नी रूपेण हरिप्रिये। वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तु ते। उद्यद्भानुसहस्राभे नयनत्रयभूषिते। रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तु ते। विचित्रवसने देवी भयदुःखविनाशिनी। कुचभारनते देवी लक्ष्मी देवी नमोस्तु ते। साधकाभीष्टते देवी अन्नदानरते नघे। विष्णवानन्दप्रदे मातर लक्ष्मी देवी नमोस्तु ते। षड्कोणपद्ममध्यस्थे षडङ्गयुवती मयि। ब्रह्मण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तु ते। देवी त्वां चन्द्रवदने सर्वसाम्राज्यदायिनी। सर्वानन्दकरे देवी लक्ष्मी देवी नमोस्तु ते। पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः। तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः।
प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसराम् तस्य चान्न समृद्धिः स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन प्रकाशात् कार्यहानिः स्यात् तस्मात् यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तिताम् ब्रह्म विद्या स्वरूपश्च महेश्वर्यप्रदायकाम् पठनात् धारणान्मर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनात् देवाः सर्वेश्वरमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्यैव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात् प्रीतिमन्योन्यतः पीत्वा कमला निश्चलागृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः अष्टोत्तरशताञ्चास्य पुरस्चारविधिः स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यति कंठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्याः सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं तिदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः सर्वैश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमवाप्नुयात् यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं शठाय भक्तिहीनाय निंदकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे यत्र तत्र न वक्तव्यं मया तु परिभाषितां दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मंत्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुंकुमेन भोर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद्विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेदविश्यासि
रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिः स्यात् सत्यां सत्यां महेश्वरी षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षड्मासार्वेत्रिभिमासे खेचरौ भवति ध्रुवम् अपुत्रो लभते पुत्र अधनो धनवान् भवेत् आरोग्ये बलवास्तस्य राजा च दासतां यात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां लक्ष्मी स्तोत्रं महापुण्यं संसारणावतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनन्तिदाम् नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्म पत्नी रूपेण हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवसने देवी भयदुःखविनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टते देवी अन्नदानरते नघे विष्णवानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षड्कोणपद्ममध्यस्ते षडंगयुवती मयि ब्रह्मण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरां तस्य च न समृद्धिः स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यां कदाचन प्रकाशात् कार्यहानिः स्यात् तस्मात् यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तिताम् ब्रह्म विद्यास्वरूपश्च महेश्वर्यप्रदायकाम् पठनात् धारणान्मर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनात् देवाः सर्वेश्वरमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्यैव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात् प्रीतिमन्योन्यतः पीत्वा कमला निश्चलागृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः अष्टोत्तरशताञ्चास्य पुरस्चारविधिः स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यति कंठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्याः सकला देवा
कारणात् पठनाद्यतः पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं तिदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः सर्वैश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहो नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः। एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमवाप्नुयात्। यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित्। भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः। गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय निंदकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे यत्र तत्र न वक्तव्यं मया तु परिभाषितां दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मंत्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गुरुचना कुमकुमेन भोर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद्विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेदविश्वासी रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिस्यात् सत्यं सत्यं महेश्वरी। षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षड्मासार्वे त्रिभिमासे खेचरौ भवति ध्रुवम्। अपुत्रो लभते पुत्र अधनो धनवान् भवेत्। आरोगी बलवास्तस्य राजा च दासतां यात्। य एवं कुरुते धीमान् स एव कमलापतिः। स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया। बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां लक्ष्मी स्तोत्रं महापुण्यं संसारणावतारकं। ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनन्तिदाम्। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे। नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते। नमो मायागृहीतांगी नमोस्तु हरिवल्लभे। सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तुते। महामाये विष्णुधर्म पत्नी रूपेण हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते। उद्यद्भानुसहस्राभे नयनत्रय भूषिते रत्नाधारे सुरेशानी
लक्ष्मी देवी नमोस्तुते। विचित्रवशने देवी भयदुःखविनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते। साधकाभीष्टते देवी अन्नदानरते नघे विष्णवानन्दप्रदे मातर लक्ष्मी देवी नमोस्तुते। षड्कोणपद्ममध्यस्थे षडङ्गयुवती मयि ब्रह्मण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते। देवी त्वं चन्द्रवदने सर्वसाम्राज्यदायिनी सर्वानन्दकरे देवी लक्ष्मी देवी नमोस्तुते। पूजाकाले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः। प्रातः काले पठेद्यस्तु मन्त्रपूजा पुरःसरां तस्य च न समृद्धिः स्यात् वर्धमानो दिने दिने। यस्मै कस्मै न दातव्यं न प्रकाश्यां कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत्। त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितां ब्रह्मविद्यास्वरूपश्च महेश्वर्यप्रदायकां। पठनाद्धरणन्मर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनाद्देवाः सर्वेश्वरमवाप्नुयुः। ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्येव कल्पे कल्पे पृथक् पृथक्। पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात्। प्रीतिमन्योन्यतः पीत्वा कमला निश्चलागृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः। अष्टोत्तरशताञ्चास्य पुरस्चारविधिः स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यति कण्ठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः। ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः। अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्याः सकला देवा धारणात् पठनाद्यतः। पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात्। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं त्विदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः। सर्वैश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः। एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरां मृत्युमवाप्नुयात्। यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहेतु तस्य विघ्नं न कुत्रचित्। भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः। गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय
निंदकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे यत्र तत्र न वक्तव्यं मया तु परिभाषितां दत्त्वा तेभ्यो महेशाने नश्यन्ति सिद्धयः क्रमात् मंत्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुंकुमेन भोर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेदविश्यासि रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिः स्यात् सत्यं सत्यं महेश्वरी षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षड्मासार्वे त्रिभिमासे खेचरौ भवति ध्रुवम् अपुत्रो लभते पुत्र अधनो धनवान् भवेत् आरोग्ये बलवास्तस्य राजा च दासतां यात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां लक्ष्मी स्तोत्रं महापुण्यं संसारणावतारकं ऋजवे सुचरित्राय विष्णुभक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनन्तिदाम् नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्म पत्नी रूपेण हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यद्भानुसहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवसने देवी भयदुःखविनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टते देवी अन्नदानरते नघे विष्णवानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षड्कोणपद्ममध्यस्ते षडंग युवती मयि ब्रह्मण्यादिस्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्रपूजा पुरःसरां तस्य च न समृद्धिः स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यां कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तितां ब्रह्मविद्यास्वरूपश्च महेश्वर्यप्रदायकाम् पठनाद्धारणान्मर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनाद्देवाः सर्वेश्वरमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्यैव कल्पे कल्पे पृथक् पृथक्
पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात् प्रीतिमन्योन्यतः कृत्वा कमला निश्चला गृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः अष्टोत्तरशताञ्चास्य पुरस्चारविधिः स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यति कंठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्याः सकला देवा कारणात् पठनाद्यतः पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं तिदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः सर्वैश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य सोचिरां मृत्युमवाप्नुयात् यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत् यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित् भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते रणे च राजद्वारे च सर्वत्र विजयी भवेत् सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभम् शठाय भक्तिहीनाय निंदकाय महेश्वरी न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे यत्र तत्र न वक्तव्यं मया तु परिभाषितां दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात् मंत्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम् अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत् गोरोचना कुमकुमेन भोर्जपत्रे महेश्वरी लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च पठित्वा भोजयेद् विप्रान् धनवान् वेदपारगान् मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेदविश्वासी रात्रौ भक्तिपरायणः तस्य सर्वार्थसिद्धिस्यात् सत्यं सत्यं महेश्वरी षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षड्मासार्वे त्रिभिमासे खेचरौ भवति ध्रुवम् अपुत्रो लभते पुत्र अधनो धनवान् भवेत् आरोगी बलवास्तस्य राजा च दासतां यात् य एवं कुरुते धीमान् स एव कमलापतिः स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः धर्मार्थकाममोक्षं च लभते नात्र संशयः इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां
लक्ष्मी स्तोत्रम महापुण्यम संसारणावतारकम ऋजवे सुचरित्राय विष्णु भक्तिपराय च दातव्यं च प्रयत्नेन परमं गोपनन्तिदाम्। नमः कल्याणदे देवी नमोस्तु हरिवल्लभे नमो भक्तप्रिये देवी लक्ष्मी देवी नमोस्तुते नमो मायागृहीतांगी नमोस्तु हरिवल्लभे सर्वेश्वरी नमस्तुभ्यां लक्ष्मी देवी नमोस्तुते महामाये विष्णुधर्मा पत्नी रूपेण हरिप्रिये वाञ्छादात्री सुरेशानी लक्ष्मी देवी नमोस्तुते उद्यत भानुसहस्राभे नयनत्रय भूषिते रत्नाधारे सुरेशानी लक्ष्मी देवी नमोस्तुते विचित्रवशने देवी भय दुःख विनाशिनी कुचभारनते देवी लक्ष्मी देवी नमोस्तुते साधकाभीष्टते देवी अन्नदानरते नघे विष्णवानंदप्रदे मातर लक्ष्मी देवी नमोस्तुते षड्कोण पद्म मध्यस्थे षडंग युवती मयि ब्रह्मण्यादि स्वरूपे च लक्ष्मी देवी नमोस्तुते देवी त्वं चंद्रवदने सर्वसाम्राज्यदायिनी सर्वानंदकरे देवी लक्ष्मी देवी नमोस्तुते पूजा काले पठेद्यस्तु स्तोत्रमेतत् समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः प्रातः काले पठेद्यस्तु मंत्र पूजा पुरःसराम् तस्य चान्न समृद्धिः स्यात् वर्धमानो दिने दिने यस्मै कस्मै न दातव्यं न प्रकाश्यां कदाचन प्रकाशात् कार्यहानिः स्यात् तस्माद्यत्नेन गोपयेत् त्रैलोक्यमङ्गलं नाम स्तोत्रमेतत् प्रकीर्तिताम् ब्रह्म विद्यास्वरूपश्च महेश्वर्यप्रदायकाम् पठनाद्धारणान्मर्त्यस्त्रैलोक्येश्वरवान् भवेत् यद्धृत्वा पठनाद्देवाः सर्वेश्वरमवाप्नुयुः ब्रह्मा विष्णुश्च रुद्रश्च धारणात् पठनाद्यतः सृजत्वति हरत्येव कल्पे कल्पे पृथक् पृथक् पुष्पाञ्जलष्टकं दिव्ये मूले नैव पठेत् ततः युगकाले कृतायास्तु पूजायाः फलमवाप्नुयात् प्रीतिमन्योन्यतः पीत्वा कमला निश्चलागृहे वाणी वक्त्रे वशेस्तस्य सत्यं सत्यं न संशयः अष्टोत्तरशताञ्चास्य पुरस्कार विधिः स्मृतः भूर्जे विलिख्य गुलिकां स्वर्णस्थां धारयेद्यति कंठे वा दक्षिणे बाह्यौ सोऽपि सर्वतपोमयः ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रं प्राप्य पार्वती माल्यानि कौसुमान्येव भवन्तीव न संशयः अस्यापि पठनात् सद्यः कुबेरोऽपि धनाधिपः इन्द्राद्याः सकला देवा धारणात् पठनाद्यतः पुष्पाञ्जलष्टकं दिव्ये मूले नैव सकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमवाप्नुयात् यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलं तिदं स्तोत्रं तु परमं पुण्यं सोऽपि पुण्यवतामरः सर्वेश्वर्यतो भूत्वा त्रैलोक्यविजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा ब्रह्मास्त्रादीनि शस्त्राणि नैव कृतन्ति तं जनां पठेद्वा धारयेद्वापि यो नरो भक्तितत्परः एतत्तु स्तोत्रमज्ञात्वा योऽर्चयेत् जगदीश्वरीं दारिद्र्यं परमं प्राप्य
शोचिरान् मृत्युमवाप्नुयात्। यः पठे प्रातरुत्थाय सर्वतीर्थफलं लभेत्। यः पठेदुभयो सन्ध्योत् तस्य विघ्नो न विद्यते। धारयेद्यः स्वदेहे तु तस्य विघ्नं न कुत्रचित्। भूतप्रेतपिशाचेभ्यो भयस्तस्य न विद्यते। रणे च राजद्वारे च सर्वत्र विजयी भवेत्। सर्वत्र पूजामवाप्नोति देवी पुत्र इवक्षितौ। एतत् स्तोत्रं महापुण्यं धर्मकामार्थसिद्धिदां। यत्र तत्र न वक्तव्यं गोवितव्यं प्रयत्नतः। गोवितं सर्वतन्त्रेषु सारात् सारं प्रकीर्तितां। सर्वत्र सुलभा विद्या स्तोत्रमेतत् सुदुर्लभं। शठाय भक्तिहीनाय निन्दकाय महेश्वरी। न्यूनांगे अतिरिक्तांगे क्रूरे मिथ्याभिभाषणे। यत्र तत्र न वक्तव्यं मया तु परिभाषितां। दत्त्वा तेभ्यो महेशानि नश्यन्ति सिद्धयः क्रमात्। मन्त्राः प्रमुखा यान्ति शापं दत्त्वा सुदारुणाम्। अशुभं च भवेत् तस्य तस्माद्यत्नेन गोपयेत्। गोरोचना कुङ्कुमेन भोर्जपत्रे महेश्वरी। लिखित्वा शुभयोगे च ब्रह्मेन्द्रो वैधृतो यथा। कुमारीं पूजयित्वा तु देवी सूक्तं निवेद्य च। पठित्वा भोजयेद्विप्रान् धनवान् वेदपारगान्। मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः। दिवा भवेदविश्वासी रात्रौ भक्तिपरायणः। तस्य सर्वार्थसिद्धिस्यात् सत्यं सत्यं महेश्वरी। षड्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा। षड्मासार्वेत्रिभिमासे खेचरौ भवति ध्रुवम्। अपुत्रो लभते पुत्र अधनो धनवान् भवेत्। अरोगी बलवास्तस्य राजा च दासतां यात्। य एवं कुरुते धीमान् स एव कमलापतिः। स एव श्रीमहादेवस्य तस्य पत्नी हरिप्रिया। बहुना किमहोक्तेन स्तवस्यास्य प्रसादतः। धर्मार्थकाममोक्षं च लभते नात्र संशयः। इति ते कथितं देवी त्रैलोक्यमङ्गलाविधां। लक्ष्मी स्तोत्रं महापुण्यं संसारणावतारकं। ऋजवे सुचरित्राय विष्णुभक्तिपराय च। दातव्यं च प्रयत्नेन परमं गोपनं तिदाम्।